ओम नमस्तेस्तु महामाये श्रीपीठे सुरपूजिते शंखचक्रगदाहस्ते महालक्ष्मी नमोस्तुते। हिरण्यवर्णां हरणीं सुवर्णरजतः स्रजां चंद्रां हिरणमयीं लक्ष्मीं जातवेदो म आवह काम आवह जातवेदो लक्ष्मीं पनमगामिनीं यस्यां हिरण्यं विन्देयं रामस्वं पुरुषानहम् अश्वपूर्वां रथमध्यां हस्तिनादप्रबोधिनीं श्रियन्दीपह्वये श्रीर्मादेवीजुषतां कां शोष्मितां हिरण्यप्राकाराम् आर्द्रां ज्वलन्तीं तृप्तां तर्पयन्तीं पद्मेशितां पद्मवर्णां कामयो बह्वहे श्रियं चन्द्रां प्रभाषां यशसा ज्वलन्तीं श्रियं लोके देवजुष्टामुदारां तां पद्मनेमीं शरणं म प्रपद्ये लक्ष्मीर्मिन्सतां त्वां वृणोमि। आदित्यवर्णे तपसोऽधिजातो वनस्पतिस्थो वृक्षोऽथ बिल्वः तस्य फलानि तपसानुदन्तु मायान्तरायाश्च बाह्या अलक्ष्मीः उपैतु मां देवसखः कीर्तिश्च मणिना सह प्रादुर्भूतो सुराटेऽस्मिन् कीर्तिमृद्धिं ददातु मे क्षुत्पिपासामलां ज्येष्ठाम् अलक्ष्मीं नाशयाम्यहम् अभूतिमसमृद्धिं च सर्वान् निर्णुत मे गृहात् गन्धद्वारान् दुराधर्षान् नित्यपुष्टां करीषिणीम् ईश्वरीं सर्वभूतानां तामयोपवहे श्रियं मनसः काममाकूतिं वाचः सत्यवसीमयि पशूनां रूपमन्यस्य मयि श्रीशयतां यशः कर्दमेन प्रजाभूता मयि सम्भव कर्दम श्रियं वासय मे कुले मातरं पद्ममालिनीम् आपाश्रयन्तु स्निग्धानि जगलितवस मे गृहे निचदेवी मातरं श्रियं वासय मे कुले आर्द्रां पुष्करणीं पुष्टिं पिङ्गलां पद्ममालिनीं चन्द्रां हिरण्मयीं लक्ष्मीं जातवेदो म आवह आर्द्रां यः कर्णीं यष्टिं सुवर्णां हेममालिनीं सूर्यां हिरण्मयीं लक्ष्मीं जातवेदो म आवह ताम आवह जातवेदो लक्ष्मीं पनमगामिनीं यस्यां हिरण्यं प्रभूतं गावो दास्यो स्वान् विन्देयं पुरुषानहं यः शुचिप्रयतो भूत्वा जुह्यादाजमन्वहम् सूक्तं पञ्चदशरसं च श्रीकामः सततं जपेत् या श्री स्वयं सुकृतिनां भवनेषु लक्ष्मी पापात्मनां हृदयां हृदयेषु बुद्धिः श्रद्धा सतां कुलजनप्रभवस्य लज्जा तां त्वां नतास्म परिपालय देवि विश्वं भगवती महालक्ष्मी।